अभिवादये, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। सर्वादौ प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः नाइजीरिया देशस्य सफलयात्रानन्तरं प्रधानमन्त्री ब्राजील देशं प्राप्तवान्। रियो डी जेनेरियो नगरे आयोजयिष्यमाणे G20 शिखरसम्मेलने भागं गृह्णीयात्। महाराष्ट्र झारखंड राज्ययोः अद्य निर्वाचनप्रचाराय अन्तिमः दिवसः। उत्तरप्रदेशस्य 9 विधानसभासनानि समेत्य चतुर्णां राज्यानां 15 आसनेषु अद्य स्थगितः भवेत् निर्वाचनप्रचारः। राजधान्यां दिल्ल्यां समीपस्थेषु क्षेत्रेषु वायुप्रदूषणस्तरः सततम् अतिनिकृष्टस्थित्यां वर्तते। अद्य प्रातः आरभ्य प्रवर्तते श्रेणीकृत प्रतिक्रियापर कार्याचरणयोजनायाः चतुर्थः स्तरः। बाइडेन इत्यसौ रशिया विरुद्धं यूक्रेन देशाय प्रक्षेपास्त्रस्य उपयोगाय अनुमतिं दत्तवान्। रशिया देशेन यूक्रेनस्य विद्युदुत्पादनकेन्द्रे कृतम् आक्रमणम्। महिला एशियन हॉकी चैंपियंस ट्रॉफी प्रतियोगितायाः उपान्त्यचक्रीयदलानि सुनिश्चितानि। उपान्त्यचक्रे भारतस्य सामुख्यं जापान दलेन सह, तत्रैव चाइना मलेशिया दलयोः मितः भवेत् सामुख्यम्। अथ वार्ताः विस्तृतीकृताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः नाइजीरिया देशस्य सफलयात्रानन्तरं ब्राजील देशस्य राजधान्यां रियो डी जेनेरियो इत्यत्र प्रधानमन्त्री प्राप्तवान्। प्रधानमन्त्री मोदी नवम्बर मासस्य 18 दिनाङ्कतः 19 दिनाङ्कपर्यन्तं रियो डी जेनेरियो इत्यत्र आयोजयिष्यमाणे G20 शिखरसम्मेलने भागं गृह्णीयात्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः नाइजीरिया देशे राष्ट्रपतिभवने भव्यस्वागतं विहितं गतम्। गतदिवसे एतस्मिन् अवधौ तस्मै गार्ड ऑफ ऑनर विशेषसम्माननमपि प्रदत्तं गतम्। अवधेयं यत् 2017 परं कस्यापि भारतीयप्रधानमन्त्रिणः एषा प्रथमयात्रा अस्ति। प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रपति भवने नाइजीरिया देशस्य राष्ट्रपतिना बोला अहमद टिनुबू इत्यनेन सह मिलितवान्। प्रधानमन्त्री नरेन्द्र मोदी अबुजा इत्यत्र भारतीय समुदायं सम्बोधितवान्। प्रधानमन्त्री द्वयोः देशयोः मैत्रीम् अथ नाइजीरिया देशस्य विकासे भारतीय समुदायस्य योगदानस्य प्रशंसाम् अकरोत्। प्रधानमन्त्रिणा उक्तं यत् भारतेन सर्वदा अन्ताराष्ट्रियमञ्चे अफ्रीका देशस्य हितविषये चर्चा कृता इति। प्रधानमन्त्री नाइजीरिया देशे योग, हिंदी, भारतीय संस्कृतीनां वर्धमानां लोकप्रियतां प्रशंसितवान्। प्रधानमन्त्रिणा उक्तं यत् अद्य भारतं नूतनगत्या अग्रेसरदस्ति। प्रधानमन्त्री विकसित भारतस्य संकल्पं पुनः उक्तवान्। 10 सालों में भारत की इकोनॉमी का साइज दोगुना हो गया है, डबल। आज भारत दुनिया की 5वीं सबसे बड़ी अर्थव्यवस्था है। याद रहेगा ना,
कितनी? और वो दिन दूर नहीं जब भारत $5 ट्रिलियन की इकोनॉमी बन जाएगा, जब भारत दुनिया की तीसरी सबसे बड़ी इकोनॉमी बन जाएगा। दिल्ल्याः परिवहनमन्त्री आम आदमी पार्टीति दलस्य नेता कैलाश गहलोतः पदात् दलाच्च त्यागपत्रं दत्तवान्। सः जनान् प्रति कृतप्रतिज्ञानाम् अपूर्तिकारणात् स्वीय त्यागपत्रप्रदानस्य कारणम् उद्धृतवान् अस्ति। एतस्मिन् विषये सः अरविन्द केजरीवालाय अपि पत्रं लिखितवान्। त्यागपत्रे सः यमुनानद्याः स्वच्छता अथ केजरीवालस्य आवासस्थलनिर्माणस्य विषयः अपि समुद्धृतवान्। दिल्ली प्रशासनस्य मन्त्रिणः आपनेतुः कैलाश गहलोतस्य त्यागपत्रे भाजपादलस्य सांसदः मनोजः तिवारी आम आदमी पार्टीदलम् आक्षिप्तवान्। तेन उक्तं यत् अहम् अनुभवामि यत् यस्मिन्नपि किञ्चिदपि सद्भावः अवशिष्टः अस्ति, सः अरविन्द केजरीवालेन सह कार्यं कर्तुं न शक्ष्यति इति। तत्रैव भाजपादलस्य राष्ट्रीय अध्यक्षः JP नड्डा झारखण्डस्य सिन्द्री इत्यत्र जनसभां सम्बोधितवान्। स्वीय सम्बोधनक्रमे केन्द्रीयमन्त्री उक्तवान् यत् UPA इत्यस्य प्रशासने झारखण्डस्य विकासाय केवलं 80,000 कोटि रूप्यकाणि एव प्राप्तानि। तत्रैव प्रधानमन्त्री मोदी 10 वर्षेषु झारखण्डराज्याय 3 लाख कोटि रूप्यकाणां राशिं प्रदत्तवान्। झारखण्डस्य विधानसभा निर्वाचनस्य द्वितीयचरणस्य प्रचारः चरमं स्पृशति। राज्ये निर्वाचनप्रचारावधौ असमराज्यस्य मुख्यमन्त्री हिमन्त बिस्वा शर्मा उक्तवान् यत् सन्थालम् आगतानाम् अवैधप्रवेशिनां निष्कासनस्य विषयः सर्वाधिकः महत्त्वपूर्णः अस्ति। मम विश्वासः अस्ति यत् अस्य निर्वाचनस्य बृहत्तमः परिणामः केवलं सन्थालात् एव आगमिष्यति इति। कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गे नागपुरे जनसभां सम्बोधितवान्। तेन उक्तं यत् महाराष्ट्रे यत्किमपि प्रगतिः अभवत् तस्मिन् कांग्रेस दलस्य महद्योगदानमस्ति। तेन उक्तं यत् कांग्रेस दलस्य प्रशासनावधौ पुणे मुम्बै नगरयोः अनेके उद्योगाः स्थापिताः। केन्द्रीय गृहमन्त्रालयेन सुरक्षाबलानि आलक्ष्य मणिपुरे सम्यक् व्यवस्थां शान्तिं च स्थापयितुं पदक्षेपान् विधातुं यथावश्यकनिर्देशाः प्रदत्ताः सन्ति। गृहमन्त्रालयानुसारेण विगतेषु केभ्यश्चित् दिवसेभ्यः मणिपुरे सुरक्षापरिदृश्यम् अत्यन्तं शोचनीयं जातमस्ति। तत्र संघर्षक्रमे समुदायद्वयमध्ये उपद्रवताः अनेके जाताः दृष्टिङ्गताः भवन्ति, येन अनेके जनाः मृताः। अथ एतस्मात् कारणात् सार्वजनिकव्यवस्थायां बाधा उत्पद्यते। अतः गृहमन्त्रालयेन प्रभावी अन्वीक्षणं विधातुं राष्ट्रियान्वीक्षणाभिकरणं परिकृतमस्ति। केन्द्रीयगृहमन्त्रालयेन तावत् तत्रत्या जनता अनुरुद्धा अस्ति यत् ते शान्तिं सन्धारयेयुः, अपप्रचारेषु न विश्वसेयुः। अथ राज्ये विधिव्यवस्था संस्थापनाय सुरक्षाबलानां सहयोगं कुर्युः इति। देशस्य राजधान्यां नवदिल्ल्यां समीपस्थेषु क्षेत्रेषु च वायुप्रदूषणस्तरः सततम् अतिनिकृष्टस्थित्यां जातमस्ति, यस्मात् जनाः सन्त्रस्ताः सन्ति। दिल्ल्यां वायुगुणवत्तासूचकाङ्कः 400 अङ्कतः उपरि एव आकल्यते। परं ह्यः 450 अङ्कतः अपि अधिकाभिलेखे जाते दिल्लीप्रशासनेन श्रेणीकृतप्रतिक्रियापर कार्याचरणयोजनायाः चतुर्थस्तरः साम्प्रतं प्रवर्तितः अस्ति, येन भारवाहियानानि दिल्लीमार्गेषु न दृष्टानि भवेयुः। परं विशेषावश्यकताः प्रपूरयितुम् एतादृशानि यानानि प्रचालितानि भवेयुः एव। अथ विद्यालयेषु 10-12 कक्षयोः छात्राः एव साक्षात् पठनाय आगन्तुं शक्नुयुः। मोदी प्रशासनस्य 10-वर्षीये कार्यकाले मध्यमवर्गस्य करभारः पूर्वापेक्षया
न्यूनः जातः अस्ति। 50 वार्षिकायः येषां जनानां तेषाम् आयकरपत्रप्रपूरणे 5 गुणिता वृद्धिः अभवत्। आयकरविवरणप्रविष्टिपराणां दत्तांशानाम् अनुसारेण 50 लक्षरूप्यकेभ्यः अधिकवार्षिकायः येषां तादृशानां जनानां संख्या गतसत्रे 39,900,000 जाता अस्ति। करचौर्यविरोधिविधेः कठोरस्य च अवैधधनरोधिविधेः च कारणाभ्याम् आयकरपत्रप्रपूरणतानां जनानां संख्या संवर्धिता अस्ति इति विश्वस्यते। तावदेतेन प्रत्यक्षकरसङ्ग्रहः अपि वर्धितः अस्ति इति ध्येयम्। द साबरमती रिपोर्ट इत्येतत् चलच्चित्रं प्रेक्षागृहेषु प्रसारितं च अस्ति। 2020तमे वर्षे जातस्य गोधरा रेलयानप्रकरणस्य विषयेण सम्बद्धानि तथ्यानि चलच्चित्रमेतत् प्रकाशयति। प्रधानमन्त्री नरेन्द्रमोदी अपि गतदिवसे एक्स इत्याख्ये सामाजिकान्तर्जालपटले चलच्चित्रस्य एतस्य प्रशंसायाम् आलोक भट्ट इत्याख्यस्य एक्स प्रयोक्तुः लेखनांशं संविभाज्य विलिखितं यत् सर्वथा सत्यम् एषा समीचीना वार्ता यत् सत्यं समक्षमायाति, तदपि तया रीत्या यया साधारणजनाः एतस्मिन् विषये द्रष्टुं शक्नुयुः। वस्तुतः मिथ्या कथा तु अल्पकालावधये एव स्थिता भवति, अन्ते परं तथ्यानि समक्षम् आयान्ति एव। चतुर्धामसु अनन्यस्य बद्रीनाथधाम्नः कपाटानां पिधानं गतदिवसे रात्रौ 9 परं जातं। तावद्ह्यः कपाटपिधानात् पूर्वं सविधानं पूजार्चनं द्रष्टुं देशविदेशेभ्यः 10,000,000 श्रद्धालवः उपस्थिताः आसन्। महिला एशियन हॉकी चैंपियंस ट्रॉफी प्रतियोगितायाः उपान्त्यचक्रीयदलानि सुनिश्चितानि। उपान्त्यचक्रे भारतस्य सामुख्यं जापानदलेन सह भवेत्। तत्रैव चाइना मलेशिया दलयोः मितः सामुख्यं भवेत्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।